सावधाना सुबलग्ने सावधाना लक्ष्मीनारायण ध्यान सावधानाः मीनः कच्छपसो गरुडमृगः कुब्जो महाभार्गवो रामो यादवनाय गोपालसखः श्रीकृष्णकल्याह्वयः लोकानां परिपालनाय जनितो देवो जगद्रक्षकः पायान्नो भगवान् पुराणपुरुषः कुर्यात् सदा मङ्गलम् सावधाना सुमुहूर्ते सावधाना शुभलग्नेः सावधाना लक्ष्मीनारायण ध्यान सावधानाः वेदव्यासपराशरो शुभमुनिः प्रह्लादयुग्माङ्गलो विश्वक्सेन विभीषणश्च हनुमान् श्रीवैनतेयादयः एतैर्भागवतोत्तमैः प्रतिदिनं संस्पूयमानोत्सुकः पायान्नो भगवान् पुराणपुरुषः कुर्यात् सदा मङ्गलम् सावधाना सुमुहूर्ते सावधाना शुभलग्नेः सावधाना लक्ष्मीनारायण ध्यान सावधानाः कल्याणं गमनीय कोमलतरैरात्राक्षकारोपणो कन्यादानसुरक्षरं सुरगुरं विप्रासुजानग्रहो बाह्वोर्कङ्कणबन्धनं दशगुणो माङ्गल्यसूत्रान्वितो सीताराघवयोर्विवाहसमये तेयादितन्मङ्गलो सावधाना सुमुहूर्ते सावधाना शुभलग्ने सावधाना लक्ष्मीनारायण ध्यान सावधाना सांगोपांग पुराण वेद्यमनघं वेदात्मिकं वैष्णवं सुस्निग्धं सुखविप्रियं शुभकरं रामायणं राजितं भव्यं भागवत प्रभावमृतं भाग्योन्नतं भासुरं पायान्नो भगवान् पुराण पुरुष कुर्यात् सदा मङ्गलो सावधाना सुमुहूर्ते सावधाना शुभलग्ने सावधाना नानावेदपुराणसारविभव श्रीवाञ्चरात्रागमः शास्त्राणामधिकैः समस्तवरदैः श्रीवैष्णवैः शाश्वतः एतैर्भागवतोत्तमैः प्रतिदिनं संसेव्यमानो हरिः पायान्नो भगवान् पुराणपुरुषः कुर्यात् सदा मङ्गलम् सावधाना सुमुहूर्ते सावधाना शुभलग्ने सावधाना लक्ष्मीनारायण ध्यान सावधाना चाणक्याः कमलामलाञ्जलिपुटेयः पद्मरागायिताः न्यस्ताराघवमस्तकेन विलसत् कुन्दप्रसूनायुधाः श्रेष्ठास्यामलकायकान्तिकलिता लायेन्द्रनीलायुधाः मुक्तास्ता शुभदा भवन्तु भवता श्रीरामवैवाहिका सावधाना सुमुहूर्ते सावधाना शुभलग्ने सावधाना लक्ष्मीनारायण ध्यान सावधाना श्रीमनोहरवंशस्थलस्य भोगेन्द्रभोजेनस्य श्रीमद्घ्राण्डवोढब्रह्माण्डनायकस्य देवदेवस्य जगत्कुटुम्बिनः यो दक्षिणार्थो देवस्याष्टलक्ष्मीः श्रीमन्नारायणस्वामिनः विद्वानवक्षिन्द्रमोहरलग्नहोरात्रे कारणवांशद्वादशां च त्रिंशां च त्रिंशरं जगानां निरन्तरमनोहूलाः स्वस्ति सर्वे शत्राः शुभैकादशस्थानवरदाः सुमुहूर्ताः सुप्रसन्नाः वरदा भवन्तु लक्ष्मी नारायण
ततः माङ्गल्यपूजां च कुर्यात् ॐ